देवताभ्यो नमः। अक्षात् इदम् अक्षतम् भगवन् श्री कुलदेवता यागच्छ यः तिष्ठत। इदम् अक्षतम् भगवन् श्री शांति कलश गणेश यागच्छ यः तिष्ठत। जलेतानि अर्घ्यस्नान्यं भगवन् श्री शांति कलश गणेशाय नमः। ओम मंगलम भगवान मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय तनुहरि। ओम जय गणेश जय। कोई सही रखा यहाँ सतावा हाथ में सतावा कोई साइड में। अंकल कहीं कुटुम उटुम सबको ना ना वो सब अपने हैं। तसम सतावा। ओम वक्रतुंडा महाकाया सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। इधर देखिएगा, हमारा हाथ देखना, हमारा हाथ देखिए ना, इधर देखिए, एक मिनट वैसे रहिए। हो गया कैमरा मैन सब दूसरी की हो, लेकिन अब हाँ हो गया। जायताम निक्कामे निक्कामे न फल वस्तु काम इसे नहीं दे रहा था यार। मंत्रार्थ सिद्ध्या संतु पूर्णा संतु मनोरथा शत्रुणा भव। चले बाबू चुमावे वाला को चलता बाबा ने कुछ इलायची हो कुछ करैत रह 5 बेर बता दीजिए। 50 रुपये ले ले हम देते ले ले मिलते हो राम लोकेशन भी समझा देंगे तो समझा रहे उधर पूछता तो ना चलिए गोरा ठीक है। हां इधर उठाओ ना उनका पर देखिएगा ए दूर पर ना पहले हटाओ अंगा चंदन को दो। एकाक्ष अपना तु गंगा नारायण विष्णु विष्णु हरि हरि एमे साक्षात उठाओ। इदम अक्षतम भगवन् श्री गणपत्यादि पंचदेवता यागच्छ यातिष्ठत। जले तानि अर्घ्यस्नान्यं भगवन् श्री गणपत्यादि पंचदेवताभ्यो नमः।